कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः। नमो नमः। स्वागतं सर्वेभ्यः। अस्माकं पूर्वाचार्येषु वेदांत देशिकाः अप्रतिमाः अपूर्वाः विशिष्टं स्थानं आवहन्ति। ते न केवलं वेदांते परं साहित्य तर्क गणितादिशास्त्रेष्वपि अप्रतिमां पांडित्यं आवहन्ति स्म। तेषां एव कृतिः इयं पादुकासहस्रम् इति। एकस्मिन् रात्रौ एव कृतम् एतत्। सहस्र अधिकाः श्लोकाः विद्यन्ते अस्मिन्। काव्यस्यास्य विषयः तु रङ्गनाथस्य पादुके। काव्यस्य वैशिष्ट्यं वर्तते यत् एकस्मिन् रात्रौ एव सर्वं पूर्णमिदं काव्यं रचितम् इति। अस्मिन् काव्ये दशाधिकनवशततमश्लोकादारभ्य पञ्चशताधिकनवशततमश्लोकपर्यन्तं बहवः चित्रबन्धाः विद्यन्ते। एकस्मिन् रात्रावेव कृतम् एतावन्तः चित्रबन्धाः अपि। प्रथमं शरबन्धं द्रक्ष्यामः। इदानीम् अस्य आकृतिं पश्यन्तु। शरः इव विद्यते। शरः इत्युक्ते बाणः। अत्रतः आरभ्य अत्र पर्यन्तं शर इव दृश्यते। इदानीम् एनं श्लोकं पठामः। स राघव श्रुतौ दृष्टा पादुका स नृपासना स राघवागतौ श्लिष्टा स्वादुमे सदुपासना। अत्र मध्ये ये अक्षराः लिखिताः ते द्वयोः अर्थयोः समानाः। ये तु एतादृशे आकारे लिखिताः। अत्र उपरि लिखितम् अक्षरं प्रथमे अर्थे पठितव्यम्, अधोलिखितम् अक्षरं द्वितीये अर्थे पठितव्यम्। तथा एव अस्ति एषः श्लोकः। इदानीं द्वितीयं चित्रबन्धं द्रक्ष्यामः। द्रष्टुमेव अतीव सुन्दरमस्ति खलु। अस्मिन् बन्धे मध्ये एकं लघु वर्तुलं वर्तते। तदभितः बृहदाकारवर्तुलं षोडशकलात्मकं वर्तुलं वर्तते। एतस्य नाम सकर्णिकषोडशदलपद्मम् इति। इदानीं द्रक्ष्यामः कथम् एषः श्लोकः पठितव्यः इति। प्रथमम् उपरि विद्यमानायां दक्षिणभागे विद्यमानायां कलायां यत् अक्षरः वर्तते तत् पठितव्यम्, पा इति। तदनन्तरं मध्ये वर्तमानम् अक्षरं पठितव्यं, पा प। तदनन्तरं कु। तदनन्तरं पुनः प। तदनन्तरं र। तदनन्तरं पुनः प। एतद्रीत्या पठितव्यं श्लोकः। इदानीं पूर्णं श्लोकं पठामि। पापा कूपा रपालीपा त्रिपादीपा दपालपा कृपारूपा जपालापा स्वापामापान् नृपाधिपा इति। अतीव सुन्दरं वर्तते खलु। प्रथममेव शरबन्धः अतीव सुन्दरमासीत्। तस्मात् क्लिष्टतरम् एतद् बन्धम्। अतीव सुन्दरं वर्तते। अग्रिमं बन्धं द्रक्ष्यामः। इदानीं तृतीयं बन्धं द्रक्ष्यामः। द्रष्टुं तु अतीव सरलं वर्तते। परं नाम पश्यन्तु। चतुरङ्गतुरङ्गबन्धः इति। वयं तु चतुरङ्गक्रीडां जानीमः एव। तस्यां क्रीडायां तुरकः कथं चलति? द्वे स्थाने चलति, तदनन्तरम् एकं स्थानम् अधः चलति। अतः यदि तुरकः
अत्र वर्तते तर्हि अत्रापि गन्तुं शक्यते अत्रापि गन्तुं शक्यते। गणितशास्त्रे एका समस्या वर्तते, तस्य नाम नाइट्स टूर इति। तस्यां समस्यायां यदि तुरगः अस्मिन् चतुष्कोणे आरभ्यते तर्हि चतुरंगफलके सर्वान् चतुष्कोणान् परिसमाप्य एव तस्मिन् चतुष्कोणे पुनः आगन्तव्यम्। यदि एकस्मिन् चतुष्कोणे पदं न्यसितं तुरगेण तर्हि पूर्णं चतुरंगफलकं परिसमाप्य एव पुनः तस्मिन्नेव चतुष्कोणे आगन्तव्यम्। तादृशीं समस्यां पूरयति एषः श्लोकः। एषः एक एव श्लोकः न, परं द्वौ श्लोकौ। अत्र पश्यन्तु, एषः तु अर्धचतुरङ्गफलकः एव, अत्र तु द्वात्रिंशत् चतुष्कोणाः वर्तन्ते। अनुष्टुप् श्लोके अपि द्वात्रिंशत् अक्षराः एव वर्तन्ते। इदानीं पश्यामः, तुरगः अत्र आरभ्यते। यदि श्लोकं सम्यग्रीत्या पठामः तर्हि अत्र आरभ्य स्थिरागसां सदाराध्या विहताकततामता सत्पादुके सरासामा रङ्गराजपदन्नय इति वर्तते। इदानीं तुरगबन्धेन एतदेव श्लोकं पठामः। यदि तादृशरीत्येन पठामः तर्हि अग्रिमं श्लोकम् आगमिष्यति। पश्यन्तु, प्रथमं तुरगः अत्र वर्तते, स्थि इत्यत्र स्थाने, तदनन्तरं ता, तथा गच्छति तुरगः, स्थिता, तदनन्तरं तृतीयस्थानं किं, सा इति। एतस्मात् चतुष्कोणादारभ्य सा पर्यन्तं गच्छति। अत्र लिखिताः संख्याः पश्यन्तु, तथैव तुरगः गच्छति। यदि तद्रीत्या एव श्लोकमेनं पठामः तर्हि नूतनं श्लोकम् आगमिष्यति, तुरगबन्धः च सम्पूर्णः भविष्यति। स्थिता स म य रा जत् पा ग त रा मा द के गवि दुरं हसाम सन्न तादा साध्या ताप क रा स रा इति। इदानीं पूर्णम् अर्धफलकं समाप्तम्, अत्रैव समाप्तम्। अत्रतः यदि अश्वः अत्र गम्यते तर्हि द्वितीयार्धफलके प्रथमं स्थानं भविष्यति अत्र। अतः येन क्रमेण अत्र गतं तेनैव क्रमेण यदि अस्मिन् अर्धफलके अपि गमिष्यामः तर्हि तुरगः सम्पूर्णं चतुरङ्गफलकं सम्पूरयति। अतः अत्र द्वौ श्लोकौ स्तः। केवलं श्लोकमेव न, परं तुरगबन्धः अपि अत्र वर्तते। अतः वेदान्तदेशिकाः न केवलं शास्त्रज्ञाः, न केवलं साहित्यज्ञाः, परन्तु गणितज्ञाः अपि आसन्। तदनन्तरम् अष्टादशशताब्दे एव यूरोप् प्रान्ते यूलर् महाभागाः तुरगबन्धं सम्पूरितवन्तः, परं ततः पूर्वमेव वेदान्तदेशिकाः श्लोकमेव रचितवन्तः। अतः अस्माभिः यदि एतौ द्वौ श्लोकौ कण्ठस्थीकृतौ तर्हि वयं तुरगबन्धं यत्र कुत्रापि कर्तुं शक्नुमः। तादृशी प्रतिभा वेदान्तदेशिकानां, तेभ्यः वयं नमस्कुर्मः।